बोले श्री देवाय छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर मुनिराय श्री आदि प्रभु आदिनाथ भगवान की जय। देवाय देवी गजराज श्री चौशीचंद्र भगवान की जय। देवाय देवी गजराज श्री महावीर स्वामी भगवान की जय। देवाय देवी गजराज श्री महावीर स्वामी भगवान की जय। हे देवाय देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर मुनिराय श्री आदिनाथ भगवान, आज जेठ कृष्ण एकम बुधवार के दिन परम पूज्य आचार्य गुरु 180 निर्भय सागर जी महाराज के आशीर्वाद से आपको शांति धारा करते हुए विनती करते कि प्रभु के वैश्विक महामारी से सब जीव को आरोग्य करे, सब जीव को सनातन करे, सब जीव को सुख संपत्ति प्रदान करे। यही भावना के साथ आज की शांति धारा पुण्यार्जित परिवार से स्वर्गवासी अरुणाबेन जी पुण्यतिथि निमित्ते चंद्रकांत भाई साकलाल चौकसी परिवार हस्ते जिग्नेश भाई तेजलबेन समस्त चौकसी परिवार से शकुंतलाबेन भिखुभाई मणिलाल संघी परिवार से समस्त संघी परिवार से शांति धारा देखने वाले, शांति धारा सुनने वाले, शांति धारा करने वाले सब लोग पुण्यार्जन करें। यही भावना के साथ बोले देवाय आदिनाथ भगवान की जय। देवाय देवी गजानन श्री चौबीस भगवान की जय। देवाय देवी गजानन श्री शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, श्री विक्रागाय नमः। ओम नमो हरते भगवते श्रीमते श्री पार्श्वतीतंकराय श्री आदिनाथतीतंकराय वागर्तप्रीताय सुप्रजानप्रयुक्ताय सर्वज्ञाय स्वयंभुये सिद्धाय बुद्धाय परमात्मने प्रमुखाय त्रैलोक्यव्याप्ताय संसार चक्रनिबंधाय अनंतस्थाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय जलपुरस्कराय सत्य जानाय सत्य ब्रह्मे धन्य ब्राह्मण गीताय श्री अधिका सावक सहित प्रमुख चतुर स्वरूप विनाशनाय घातिकर्म विनाशनाय अघातिकर्म विनाशनाय अपायमस्माकं चिनिता विनिता मृत्यों चिनिता विनिता अधिकामं चिनिता विनिता अधिकामं चिनिता विनिता क्रोधं चिनिता विनिता अग्निं चिनिता विनिता सर्वशत्रुं चिनिता विनिता सर्वोत्सर्गं चिनिता विनिता सर्वविघ्नं चिनिता विनिता सर्वभयं चिनिता विनिता स्वराग्भयं चिनिता विनिता सचौर्भयं चिनिता विनिता स्वदुष्भयं चिनिता विनिता सम्मुखभयं चिनिता विनिता सर्वात्मचक्रभयं चिनिता विनिता सर्वपरमन्त्रं चिनिता विनिता सर्वरोगं चिनिता विनिता सर्वक्षयरोगं चिनिता विनिता रोगं चिनिता विनिता सर्वरोगं चिनिता विनिता सर्वधर्माणिं चिनिता विनिता सर्वचतुर्माणिं चिनिता विनिता सर्वगजमाणिं चिनिता विनिता सर्वशुमाणिं चिनिता विनिता सर्वगोमाणिं चिनिता विनिता सर्वमहिषमाणिं चिनिता विनिता सर्वधान्यमाणिं चिनिता विनिता सर्ववृक्षमाणिं चिनिता विनिता सर्वगुल्माणिं चिनिता विनिता सर्वपद्माणिं चिनिता विनिता सर्वपुष्पमाणिं चिनिता विनिता सर्वफलमाणिं चिनिता विनिता स्वराष्ट्रमाणिं चिनिता विनिता स्वदेशमाणिं चिनिता विनिता सर्वविश्वाणिं चिनिता विनिता सर्वकालसाधिनी भयं चिनिता विनिता सर्वेन्द्रियं चिनिता विनिता सर्वोणीयं चिनिता विनिता सर्वकर्माष्टकं चिनिता विनिता। ओम सुदर्शन महाराज मम चक्रैकं तेजोबल सर्वे शांतिं कुरु गुरु रजनानन्तरं कुरु गुरु सौर्यानन्तरं कुरु गुरु गोकुलानन्तरं कुरु गुरु स्वर्ग्राम नगर कीरकरवटमण्डलपत्रमुख सर्वानन्तरं कुरु गुरु लोकानन्तरं कुरु गुरु केशानन्तरं कुरु गुरु यजमानानन्तरं कुरु गुरु सर्वं दुःखं मननदहत यस्वं श्लोकव्याधिवसमजितं अभयक्षेमारोग्यस्वस्य सजते वैश्विक महामारी संकट निवारणार्थ सर्वसंकटराय भारतरत्न जगमुनिमाता संविधान पावन चरमा मनवचन काजीवारपाल नमोस्तु नमोस्तु नमोस्तु। कुमटा नगरे अतिशय क्षेत्रे देवाई देवी गजराज श्री आदिनाथ मंदिरे साक्षात विराजमान परमपूज्याचार्य गुरुदेव स्वामी निर्भय सागर जी महाराज पावन चरणों में मनवचन काजीवारपाल नमोस्तु नमोस्तु नमोस्तु। समस्त मुनि संन्यास लाभेतु, समस्त मुनि संन्यास लाभेतु। शांति वाला पुण्यार्जित परिवार से स्वर्गवासी अरुणाबेन पुण्यतिथि निमित्ते चंद्रकांत भाई साकलाल चौकसी परिवार से हस्ते जिग्नेश भाई तेजलबेन समस्त चौकसी परिवार से शकुंतलाबेन भिखुभाई मणिलाल संघी परिवार से समस्त संघी परिवार से शांतिदार देखने वाले, शांतिदार सुनने वाले, शांतिदार करने वाले सकल दिगंबर जैन समाज से सर्वे शांतिरस्तु सदास्तु, तुष्टिरस्तु सदास्तु, पुष्टिरस्तु सदास्तु, शांतिरस्तु सदास्तु, कल्याणमस्तु सदास्तु, शोकमस्तु सदास्तु, नित्यमारोग्यमस्तु सदास्तु, दीर्घायुरस्तु सदास्तु, विजयोस्तु सदास्तु, शक्तिरस्तु सदास्तु, भक्तिरस्तु सदास्तु, अस्माकं कलोनगरे समृद्धिरस्तु सदास्तु, कुलगोत्रधनं धान्यं सदास्तु, चतुर्वास्तिकत्वेन ब्रह्मणः। મુનિસૂદનાથ મુનિસૂદનાથ નિવિનાથ પાર્શ્વનાથ આદિનાથ શાંતિનાથ પાર્શ્વમિત્રમ નમઃ. ઇત્તનેન મંત્રેણ ઉપરંત ગર્ભવર્તનમ ઓમ હ્રીં સુમંતમ ભગવંતમ કૃપાસતમ પુષ્પાદિમાమి પર્યંત ચદંબરમ દેવ ભારત દેશે ગુજરાત પ્રાંતે કલોલ નામ નગરે અતિશય ક્ષેત્રે દિવાય દેવી ગજરાશી આજ્ઞાતિક મંદિરે માસાનુમાસ શ્રેષ્ઠ માસે જ્યેષ્ઠ માસે કૃષ્ણપક્ષી એકમને બુધવારો સુધીને નિહાળિકાણમ સહસ્રાવિકાણમ સકલ કર્મક્ષયાર્થમ જલધારા શાંતિદાન કરોતિ સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. ઓમ હ્રીં જગ શાંતિ કરાય શ્રી શાંતિનાથાય નમઃ. સર્વત્ર શાંતિ કરો કરો સ્વાહા. સર્વત્ર શાંતિ કરો કરો સ્વાહા. સર્વત્ર શાંતિ કરો કરો સ્વાહા. સંભોજ.